ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादि राधे गोविंद सर्वकारण कारण चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षावृतेषु सुरभिरविपालयन्तम् लक्ष्मी सहस्रशतसम्भ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुं वनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं।